ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य 19 पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् पाठे सर्वादौ तावत् यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इत्यत्र प्रत्यये इति पदग्रहणाभावे प्रत्ययसहितस्य ततोप्यधिकस्य वा मा भूत् इति सिद्धान्त स्वीकारे अथवा अस्य सिद्धान्तस्य ततोप्यधिकस्य मा भूत् इत्यंशस्य विमर्शे देवदत्तः ओदनमवाक्षीत् इत्यादौ समग्रस्य वाक्यस्य आरम्भे देवदत्त इति पदात् अपि पूर्वम् अडापत्तिः अडागमापत्तिः स्यात्, अनिष्टापत्तिः सा स्यात्, सा यथा न स्यात्, तदर्थं तत्र प्रत्यये इति ग्रहणं कर्तव्यम् इति अस्माभिः पठितं। ततः टाङ्गसिंहस्वामिनाथस्याः इत्यादिभिः अग्रे पठिष्यमाणैः सूत्रैः अङ्गसम्बद्धं कार्यं कर्तव्यमिति कृत्वा अङ्गस्य इति अधिकारः आदौ ज्ञातः। ततः नाम पूर्वम् अङ्गं किम् इति ज्ञातम्, अङ्गस्य अधिकारः अष्टाध्याय्यां क्व इति ज्ञातं। ततः परञ्च टाङ्गसिंहस्वामिनाथस्याः इति सूत्रं पठितम्। अकारान्तानाम् अङ्गादीनां क्रमात् इनादयः आदेशाः स्युः इति सूत्रस्य अर्थः दृष्टः। राम टा इत्यवस्थायाम् इनादेशे सति रामेण इति रूपं साधितम्। ततश्च तृतीया द्विवचने रामाभ्याम् इति रूपम् अस्माभिः पठितं। तत्र रामाभ्याम् इत्यवस्थायां सुपिच इत्यनेन सूत्रेण दीर्घः कृतः। सुपिच इत्यस्य च सूत्रस्य अर्थः यज्ञादौ सुपि परे अतोऽङ्गस्य दीर्घः स्यात् इति अस्माभिः पठितः। ततः तृतीया बहुवचने भिसः स्थाने ऐस विधायकं सूत्रम् अतो भिस ऐस इति अस्माभिः पठितं। तत्र अकारान्तात् अङ्गात् भिस ऐस स्यात् अनेकाल्त्वात् सर्वादेशः अयं भवति। राम ऐस् इत्यवस्थायां रामैस् सस्यऋत्वविसर्गे सति रामैः इति रूपं सिद्ध्यति इति तत्र अस्माभिः दृष्टम्। ततः चतुर्थी विभक्तेः एकवचनस्य प्रसङ्गे ङेर्यः इति सूत्रम् अस्माभिः पठितम्। तेन उच्यते यत् अतः अङ्गात् परस्य ङे इत्यस्य आदेशः स्यात् इति। रामाय इति रूपं च अस्माभिः तत्र साधितम्। तत्र विशिष्टः कश्चन विचारः प्रवृत्तः। राम इति शब्दात् ङे प्रत्यये परतः तस्य यादेशे सति ययादित्वं तु लभ्यते। यतः सुपिच इत्यनेन राम इत्यत्र मकारोत्तरवर्तिनः अकारस्य भवति दीर्घः कर्तव्यः। तर्हि तत्र सुपिच इत्यनेन इत्यस्मै सूत्राय ययादिपरकत्वमेव न, तस्य सुप्त्वमपि अपेक्षितं भवति। अतः तत्र य इति आदेशः सः तु सुप्सु नान्तर्भवति अथवा सुपि प्रत्याहारे नान्तर्भवति इति कृत्वा तत्रोक्तं स्थानिवद्भावेन
प्रकृते ङे इत्यस्मिन् विद्यमानः सुप्धर्मः यादेशे आरोप्यते ततः अयं यादेशः सुप्त्वम् अवाप्य सुबपि भवति इति कृत्वा ञञादिपरकत्वं यदा लब्धं भवति तदा तत्र सुपि च इत्यनेन दीर्घः अपि भवति। तत्र व्याख्यागताः विचाराः दृष्टाः, पूर्वपक्षाः दृष्टाः, उत्तरपक्षत्वेन च तेषां समाधानं कृतं। गतपाठस्य अन्ते च व्याख्यायाः पङ्क्तिः इत्थम् आसीत्, नाम तत्र पूर्वपक्षस्य निरासः कश्चन आसीत्। इह दीर्घस्य ज्ञयादिसुभाश्रयतया आदेशगतयकाररूपालाश्रयत्वेऽपि तस्मिन् कर्तव्ये यादेशस्य स्थानिवद्भावे सुप्तं भवत्येव। दीर्घस्य आदेशगतयकाररूपालाश्रयत्वेऽपि स्थान्यलाश्रयत्वाभावात् इति। तत्र च सुब्धर्मः केवलस्य एकस्य एव वर्णविशेषस्य अथवा अल्पर्यायस्य सुपः एव धर्मः न सुप्त्वम् इति। तत्तु भ्यामादौ अनेकालापन्नेषु सुप्सु अपि वर्तते एव सुप्त्वम् इति कृत्वा सः न एकाल्धर्मः अनेकाल्धर्मः इति कृत्वा प्रकृते स्थानिवद्भावेन तत्सुप्तधर्मं सः सुप्तधर्मः आदेशे अध्यारोपेण लभ्यते एव। अतः तत्र रामाय इति अस्य रूपस्य सिद्धिर्जायते एव दीर्घेण। एतावान् विचारः नवदशे पाठे गते पाठे प्रवृत्तः। तदधुना अजन्तपुंलिङ्गप्रकरणस्यास्य 20 पाठः, अग्रिमः पाठः भवति तत्र आरब्धः इति। अग्रे व्याख्याता किं कथयन्नस्ति इति पश्यामः। मूले उक्तं खलु, इह स्थानिवद्भावेन यादेशस्य सुप्त्वात् सुपि च इति दीर्घः, एवं किल। तत्र कथयन्नस्ति किञ्चित् किम् अकृतसार्वधातुकयोर्दीर्घः इति तु परमप्यत्र नोपन्यस्तम् इति। भवन्तः सकृत् अकृतसार्वधातुकयोर्दीर्घः इत्यस्य अर्थं विचारयन्ति चेत् तर्हि अत्र अयं विचारः कुत आरब्धः इति किञ्चित् गृहीतुं शक्यते। अकृतयकारे नाम कृतभिन्नः यः यकारः सार्वधातुके यकारे च परतः, असार्वधातुके यकारे च परतः, यकारे च ङिति परतः स च ङित् स्यात्, अजन्तस्य अङ्गस्य दीर्घः भवति इति तस्य सूत्रस्य भवति अर्थः। सम्यक्। एवं तर्हि तत्र कथयति इति तु परमप्यत्र नोपन्यस्तं। परमपि नाम सप्तमाध्यायस्य 4. पादस्य 25तमं सूत्रं भवति। किम् अकृतसार्वधातुकयोर्दीर्घः सुपि च येन अस्माभिः रामाय इत्यत्र दीर्घः कृतः, तत्तु सप्तमाध्यायस्य 3. पादस्य 200तमं सूत्रं भवति। तर्हि 3. सूत्रं सुपि च 3. पादस्य सूत्रं सुपि च 4. पादस्य सूत्रम् अकृतसार्वधातुकयोर्दीर्घः। सूत्रस्य सामान्येन अर्थं यदि पश्यामः तर्हि इत्थं भासते यत् अकृतसार्वधातुकयोर्दीर्घः इत्यनेन सूत्रेणापि तत्र विद्यमान नाम राम इत्यत्र विद्यमानस्य अकारस्य दीर्घः कदाचित् भवेत् इति।
तर्हि तत्र उक्तम् इति तु परमप्यत्र नोपन्यस्तं, नाम तेन तु अत्र दीर्घः नोक्तः। कथयति अग्रे अकृतसार्वधातुकयोः इति पर्युदासबलेन, नाम अकृतसार्वधातुकयोः इति निषेधबलेन। पर्युदासः नाम पर्युदासः सदृग्राही, प्रसज्यस्तु निषेधकृत् इति अनचिच इत्यादौ अस्माभिः अनयोः द्वयोः तत्र निषेधयोः अर्थः खलु पठितः। अतः पर्युदासबलेन अर्थात् निषेधबलेन तस्य असुपि एव प्रवृत्तेः इत्याहुः। नाम सुभिन्ने यकारे परतः एव तस्य प्रवृत्तिः भवति। कस्य? अकृतसार्वधातुकयोर्दीर्घः सुपि यकारे परतः तु तस्य प्रवृत्तिः न भवति इति सिद्धान्तः कृतः वर्तते। सम्यक्। अतः एव प्रकृते सुपि च इत्यनेन एव दीर्घः उक्तः, अकृतसार्वधातुकयोर्दीर्घः इत्यनेन तु दीर्घः नोक्तः। एवम् अयं विचारः अत्र श्रुतः, कदाचित् अग्रिमेषु प्रकरणेषु अपि प्रयोजनाय स्यात् इति अयं कश्चन विचारः अत्र एकः सम्पन्नः। रामाय इत्यनेन दीर्घः कर्तव्यः। रामाय इत्यत्र रामय इत्यत्र सुपि च इत्यनेन दीर्घः क्रियते। ङेर्य इत्यनेन यादेशः यः क्रियते तस्मिन् सुप्त्वधर्मारोपः भवति, ततः दीर्घोऽपि सम्पद्यते इति विचारः सम्पन्नः। इदानीं प्रकृते अग्रे अतीव विशिष्टः कश्चन विचारः सम्पद्यमानः वर्तते। सः विचारः अस्माभिः अवगन्तव्यः वर्तते। तत्र अग्रे काचित् परिभाषा अस्ति उच्यमाना। समीचीनम्। तस्याः परिभाषायाः पठनम् इदानीम् अस्माभिः कर्तव्यं वर्तते। व्याख्याता कथयति स्यादेतत्, नाम परिभाषाम् आदौ बोधयन् अस्ति। वयं किं करिष्यामः? परिभाषाम् आदौ अवगच्छामः। समीचीनम्। ततः परिभाषाम् अवगत्य परिभाषायाः प्रयोजनम् एकस्मिन् उदाहरणे पश्यामः। परिभाषायाः किं प्रयोजनं, परिभाषया किं सिद्ध्यति, एकवारं पश्यामः। ततः परं रामाय इत्यादौ, रामाय इति प्रयोगे एषा या परिभाषा वर्तते तस्याः सम्प्राप्तिं पश्यामः। तस्याः सम्प्राप्तिद्वारा का अनिष्टता जायमाना अस्ति, ताम् अनिष्टताम् अवगच्छामः। ततः तत्र तस्याः अनिष्टतायाः निरासः अथवा निवृत्तिः कथं कर्तव्या इति चापि विषयं वयं तत्र द्रक्ष्यामः। समीचीनम्। अस्तु, कथयति व्याख्याता, कथयति स्यादेतत्, नाम एतत् स्यात्, किं स्यात् तद् अग्रिमविवरणद्वारा अस्माभिः ज्ञातव्यं वर्तते। कथयति सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इत्यस्ति परिभाषा। मूलेऽपि भवन्तः एतां परिभाषां पश्यन्तः स्युरेव। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषाम् आदौ बोधयन् अस्ति। ततः अग्रे अर्थमपि वक्ष्यति। प्रसङ्गेन सह तस्याः सम्बन्धं, नाम प्रकृते रामाय इति प्रयोगे तस्याः सम्बन्धमपि वदिष्यति। परन्तु ततः अपि पूर्वं परिभाषायां विद्यमानानां पदानां सामान्यतया पदपरिचयं कुर्मः। किं पदं कस्यां विभक्तौ वर्तते इत्यादि।
तत्र सन्निपातलक्षणः सन्निपातः लक्षणं यस्य सः सन्निपातलक्षणः प्रथमाविभक्तेः एकवचनं प्रकृते भवति। विधिः विधिः इति प्रथमाविभक्तेः एकवचनं भवति। एवं खलु तत्र विधिः इति शब्दः पुल्लिङ्गे भवति, पुल्लिङ्गस्थः अयं शब्दः भवति इति कृत्वा सन्निपातलक्षणः इति तस्य विशेषणं यद्वर्तते तदपि पुल्लिङ्गे एव अस्ति, अतः सन्निपातलक्षणः इति तत्र श्रूयते। समीचीनं। सामान्येन लक्षणम् इति नपुंसकलिङ्गे व्यवह्रियते, परन्तु प्रकृते बहुव्रीहिसमासकारणात् तत्र अन्यपदार्थप्रधानत्वात् नाम अन्यपदार्थः तत्र विधिः भवति इति कृत्वा पुल्लिङ्गत्वं श्रूयते। एवं खलु निमित्तं सन्निपातलक्षणः विधिः अनिमित्तम्। अग्रे किमस्ति, अग्रिमं पदं किमस्ति परिभाषायाः, अनिमित्तम् इति वर्तते। एवं खलु न निमित्तम् अनिमित्तम् इति तत्र तस्य विग्रहः ज्ञातव्यः। नै समासः तत्र भवति। समीचीनं। यस्य क्षन्तव्यः अनिमित्तं तद्विघातस्य, अग्रे उच्यते तद्विघातस्य इति पदं। तस्य विघातः तद्विघातः, तस्य तद्विघातस्य इति विग्रहः। सम्यक्। व्याख्यातारम् अग्रे अनुसरामः। किं कथयति, बोधयति। इदानीं पदार्थं बोधयति, नाम परिभाषायां विद्यमानानां पदानाम् अर्थं कथयति। तत्र कथयति सन्निपातः नाम संश्लेषः, अथवा इतोपि सरलतया यदि अहं कथयामि, सम्बन्धविशेषः। नाम एकस्य आश्रयस्य द्वारा अथवा एकस्य आश्रयेण अपरेण सह विशिष्टः सम्बन्धः यः भवति सः सन्निपातः इत्युच्यते, अथवा संश्लेषः इति यत्र उक्तं वर्तते तत् संश्लेषः नाम सम्बन्धविशेषः एव। कीदृशः सम्बन्धविशेषः तद् उदाहरणे स्पष्टं भविष्यति। सम्यक्। अग्रे कथयति लक्षणं निमित्तं। लक्षणं नाम लक्षणमित्यस्य निमित्तम् इति नैव सन्निपातः संश्लेषः, सन्निपातः अर्थात् संश्लेषः, लक्षणमित्यस्य निमित्तम् इति अर्थं कुर्वन् अस्ति। नाम सम्बन्धः नाम संश्लेषः निमित्तं यस्य, अर्थात् सन्निपातः लक्षणं यस्य। एतदेव नाम पर्यायशब्दैः कथयन् अस्ति व्याख्याता। किं, संश्लेषः निमित्तं यस्य। तदर्थं पङ्क्तौ सन्निपातः इत्यस्य आदौ अर्थं कथयति संश्लेषः, तदनन्तरं लक्षणम् इत्यस्य अर्थं कथयति निमित्तं यस्य सः सन्निपातलक्षणः इति। सः कः, सः विधिः इत्युक्तं खलु। कथयति विधिः कार्यम् अथवा विधानम्। एवं खलु। कथयति तद्विघातस्य नाम तस्य विघातस्य, तस्य कस्य, तस्य सन्निपातस्य, तस्य सम्बन्धविशेषस्य, ययोः कारणात्, ययोः द्वयोः कारणात् अथवा ययोः द्वयोः सम्बन्धविशेषात् एवं खलु सन्निपातलक्षणः विधिः। तत्र यः विधिः क्रियमाणः वर्तते सः अनिमित्तं नाम निमित्तं न भवति, अर्थात् कारणं न भवति तस्य विघातस्य, तस्य कस्य, तस्य सन्निपातस्य।
विघातस्य नाम नाशस्य कारणं न भवति। सम्यक् इति सामान्यः अर्थः, सरलः अर्थः। व्याख्यात्रा च यः उक्तः अर्थः तद्विषये मया अत्र उक्तम्। विशेषस्तु अस्य एव लक्षणस्य अथवा अस्याः परिभाषायाः उदाहरणे सङ्गतिः कर्तव्या अस्ति अस्माभिः। तद् अचिरेण करिष्यते। कथयति अग्रे नाम विघात इति शब्दस्य रूपसिद्धिं कुर्वन् अस्ति। किं कथयति? कर्मण्यण् इति कर्मणि उपपदे कर्तरि अण्। नाम कर्मणि उपपदे सति कर्तरि अण् भवति। नाम केन? कर्मण्यण् इत्यनेन। कस्मात् धातोः? हन् इति धातोः। एवं खलु? तद् इति कर्म वर्तते, तच्छब्देन कर्म अत्र बोध्यते। तद् विहन्ति इति तद्विघातः। एवं खलु? यतः कर्तरि अण् वर्तते अत्र, तर्हि तद् वि इति पूर्वकात् हन् धातोः अण् प्रत्यये अणि प्रत्यये सति तद्विघात इति शब्दः सिद्ध्यति इत्यर्थः। कर्मण्यण् इति कर्मणि उपपदे कर्तरि अण् नाम कर्तर्यर्थे अत्र अण् भवति। अत्र अग्रे प्रक्रियां दर्शयति। हनस्तो चिण्णलोः इति तकारः। नाम तद् वि हन् इत्यवस्थायां यः नकार हन् इति धातोः नकारः अस्ति तस्य स्थाने तकारः तादेशः तकारादेशः विधीयते। एवं खलु? ततः कथयति होहन्तेः इति कुत्वं। होहन्तेषु इति एकं सूत्रमग्रे पठिष्यते। तेन कुत्वं विधीयते। नाम हकारस्य स्थाने तत्र घकारः आगच्छति, उपधः दीर्घः भवति। तन्न उक्तं, परन्तु तदपि ज्ञातव्यं। का स्थितिः जाता? तद् वि घत् इति खलु स्थितिः जाता। उपधः दीर्घः भवति अतुपधयाः। तद्विघात मेलनेन तद्विघाता सुप्रत्ययः सस्य ऋत्वे विसर्गे सति तद्विघातः इति रूपं सिद्धं भवति। समीचीनं। कथयति अग्रे सन्निपातविघातकस्य न निमित्तम् इत्यर्थः। निमित्तशब्दः नपुंसकलिङ्गे भवति, अतः निमित्तम् अनिमित्तम् इति प्रयुक्तं सूत्रे। किं निमित्तकं न भवति? सन्निपातलक्षणः यः विधिः भवति तन्निमित्तं न भवति, कारणं न भवति। कस्य? सन्निपातस्य विघातस्य। एवं खलु? नाम यस्य संयोगम् आदाय उत्पन्नः अथवा जातः विधिः कश्चन, सः तस्य विघातकः, तस्य विनाशकः न भवति इति अग्रे कथयति। उपजीवकम् उपजीव्यस्य विघातकं न भवति इति यावत्। नाम यत् उपजीवकं भवति तद् उपजीव्यस्य विघातकं न भवति। एतत् इतोपि सरलतया कथयामि। मां कोऽपि पोषयन् अस्ति अथवा कस्यचित् कारणात् अहम् उत्पन्नः इति चिन्तयन्तु। अहं नाम यः कोऽपि। कयोश्चित् द्वयोः संयोगेन अथवा कयोश्चित् द्वयोः उपकारेण अथवा कयोश्चित् द्वयोः कारणेन अहम् उत्पन्नः। समीचीनं। तर्हि अहं तेषामेव विघातं कुर्यां, तयोः एव विघातम् अर्थात् विनाशं कुर्याम् इति न भवति। लोके तु तद् कार्तज्ञ्यम् इत्युच्यते, दौष्ट्यं वा उच्यते। शास्त्रेऽपि तादृशम् अस्ति। अत्र कश्चन विधिः यदि कस्माच्चित् सन्निपातः नाम सम्बन्धविशेषः, नाम कयोश्चित् द्वयोः मध्ये कश्चन सम्बन्धविशेषः, तत्सम्बन्धविशेषमादाय कश्चन विधिः उत्पन्नः, तर्हि सः विधिः ययोः सकाशात् अत्र लब्धः वर्तते, आगतः वर्तते, उत्पन्नः वर्तते, सः विधिः तस्य विघातकः, तस्य विनाशकः न भवति इति परिभाषायाः एषः अर्थः, सरलः अर्थः।
एतावत् पर्यन्तं व्याख्यां दृष्ट्वा श्रुत्वा इतः परं मां किञ्चित् भवन्तः श्रोतारः शृण्वन्तु। अस्माभिः एषा परिभाषा किमर्थम् उक्ता विद्वद्भिः, किम् अस्याः परिभाषायाः अस्ति तत्र प्रयोजनं, तदस्ति विचारणीयम्। नाम किं लक्ष्यम् एतेन सिद्ध्यति, किम् उदाहरणम् एतेन सिद्ध्यति। तद् उदाहरणम् अहम् आदौ एव भवत्सु श्रोतृषु स्पष्टीकर्तुम् इच्छामि, अर्थात् अस्याः परिभाषायाः प्रयोजनं वक्तुम् इच्छामि। ततः परं किमर्थम् अत्र एषा परिभाषा उच्यमाना वर्तते तस्याः अस्माभिः तस्य विचारस्य अस्माभिः विमर्शः करिष्यते। समीचीनं। तर्हि तत्र आदौ अस्माभिः अकारान्तपुल्लिङ्गशब्दस्य एकस्य रूपसिद्धिः तत्र कर्तव्या। सः शब्दः तस्य पदस्य रूपसिद्धिः कर्तव्या। पदम् एवं भवति शतानि अथवा सहस्राणि इति पदद्वयं स्वीकर्तुं शक्यते। उभयोः एकत्र एव यदि तत्र अस्माभिः रूपसिद्धिः सम्यक्तया अवगता यदि, तर्हि सहस्राणि इत्यत्रापि तत्र विषयः अवगतः भविष्यति सम्यक्। तर्हि तत्र शतानि इत्यस्य एकस्य रूपसिद्धिं कुर्मः। समीचीनं। शत इति मूलशब्दः भवति, वयं जानीमः, नपुंसकलिङ्गे व्यवह्रियते। तस्य बहुवचने शतानि इति रूपं भवति। शत इति शब्दात् प्रथमा विभक्तेः एकवचने, भवन्तः सहस्र इत्यत्रापि चिन्तयन्तः गच्छन्तु। शत इत्यत्र प्रथमा विभक्तेः बहुवचने जस् प्रत्ययः, एवं खलु, शत जस्। अस्य जस् इति प्रत्ययस्य स्थाने तत्र शी आदेशः भवति। जश्शसोः शी अग्रे पठिष्यते। शी इत्यस्य इ अवशिष्यते। शत इ। समीचीनं। शत इ इत्यवस्थायां तत्र नुमागमः भवति। नुमागमः केन भवति इति चेत् नपुंसकस्य झलचः इति एकं सूत्रं वर्तते। समीचीनं। नपुंसकस्य झलचः इति सूत्रं किं कथयति इति चेत् नपुंसकस्य झलन्तस्य च सर्वनामस्थाने परतः नुमागमः भवति इति। तर्हि शत इति शब्दः नपुंसकलिङ्गे विद्यमानः वर्तते। अस्मात् शत इति शब्दात् नपुंसकलिङ्गात् यदा परतः सर्वनामस्थानसंज्ञकः कश्चन प्रत्ययः भवति, परतः कः वर्तते? शी अस्ति। अस्य शी इत्यस्य सर्वनामस्थानसंज्ञा शी सर्वनामस्थानम् इत्यनेन विधीयते, एवं खलु। अतः प्रकृते स्थितिः नाम नुमागमः भवति नपुंसकस्य झलचः। यतः नुमागमाय नुमे यद्यदपेक्षितं तत्तत् सर्वमत्र लभ्यमानं वर्तते। नपुंसके विद्यमानं प्रातिपदिकमस्ति शत, ततः परतः वर्तते शी, तस्य सर्वनामस्थानसंज्ञा वर्तते। अतः सर्वनामस्थानसंज्ञके परतः अत्र शत इति शब्दस्य नुमागमः भवति। नुम् मित्, तस्य नकारः अवशिष्यते। अतः मित्वात् मिदचोन्त्यात् परः इति परिभाषाबलात् शत इत्यस्य अन्ते आगत्य तिष्ठति नुम्। का स्थितिः जायते? शत न इ। तदनन्तरम् अत्र उपधः दीर्घः भवति। तद्विधानं वयम् अग्रे पठिष्यामः। अर्थात् तकारोत्तरवर्तीयः अकारः तस्य दीर्घः भवति। शतान् इ मेलनेन शतानि इति रूपं सिद्धं भवति। समीचीनम्।
इदानीं रूपसिद्धिः ज्ञाता, इदानीं सैद्धान्तिकः विचारः अत्र कर्तव्यः वर्तते। सन्निपातलक्षणो विधिनिमित्तं तद्विघातस्य इत्यस्याः परिभाषायाः अर्थः अस्माकं बुद्धौ वर्तते। सम्यक्। तत्र पश्यन्तु, शत इ इ अर्थात् तत्र शी अस्ति, शी इत्यस्य इ अवशिष्यते। शी कस्य स्थाने कृतः? जसः स्थाने कृतः, एवं खलु? नाम जस् धर्मः अपि अस्मिन् शी आदेशे वर्तते। सः सर्वनामस्थानसंज्ञकः। प्रकृते अत्र अतीव अवधानं कुर्वन्तु। अयं यः नुम् उत्पन्नः वर्तते, सः शत इति नपुंसकलिङ्गे विद्यमानस्य प्रातिपदिकस्य कारणात् शी इत्यस्य च कारणात् उत्पन्नः वर्तते। नपुंसकस्य झलचः इत्यनेन किमुक्तं? नाम नपुंसके विद्यमानात् प्रातिपदिकात् अजन्तात् परतः यदा सर्वनामस्थानसंज्ञकः प्रत्ययः भवति, शी इत्यस्य सर्वनामस्थानसंज्ञा वर्तते एव शी सर्वनामस्थानम् इत्यनेन, तदा तस्य अजन्तस्य नुमागमः भवति इति। अर्थात् अनयोः द्वयोः कारणात् अयं नुम् उत्पन्नः वर्तते। समीचीनं। शतन् शी शतन् इ, नाम शत इ इत्यत्र यः नुमागतः, यदि परतः शी न भविष्यत्, अजन्तम् अङ्गं विद्यमानं प्रकृते नपुंसकलिङ्गे शत इति न भविष्यत्, तर्हि अयं नुम् न प्राप्तुं शक्यते स्म। एवमस्ति खलु? तर्हि अनयोः कारणात् एष नुम् उत्पन्नः वर्तते। समीचीनम्। इदानीम् इतः अग्रे अस्माकं विचारः आरब्धः भवति, नाम परिभाषासम्बद्धः विचारः। तत्र आदौ समस्या उत्पाद्यते अथवा उत्पन्ना भवति। का? शत इति शब्दः संख्यावाचकः किल? एवं संख्यावाचकः। नुमागमः यदा जातः, तदा एषा संख्या इदानीं नकारान्ता सम्पन्ना किल? सत्यं, नकारान्ता सम्पन्ना। यतः नुमा लब्धः नकारः अस्याः संख्यायाः अन्ते खलु अस्ति। समीचीनं। तर्हि प्रकृते अस्याः नकारान्तसंख्यायाः षट् संज्ञा भवति। तत् सूत्रमग्रे पठिष्यते। सूत्रं किम् अस्ति? भवद्भिः श्रुतं स्यात्, षणान्ता षट् इति। कः अर्थः? षकारान्ता संख्या का भवति? षष् इति। षष्ठे स्थाने या संख्या भवति। अस्तु। नकारान्ता च या संख्या, तस्याः संख्यायाः अथवा तत्संख्यावाचकस्य शब्दस्य यः षकारान्तः नकारान्तो वा षट् संज्ञा भवति। एवं खलु? तर्हि इदानीं नुमागमानन्तरं शतन् इति संख्या नान्तत्वं प्राप्तवती, अतः शतन् इति संख्या इदानीं षट् संज्ञिका वर्तते। तस्याः षट् संज्ञा वर्तते, षणान्ता षट् इत्यनेन। अस्तु, भवतु। किं तेन षट् संज्ञा भवतु इति चेत् सत्यम् अस्ति इति कृत्वा तत्र अन्यत् विधानं प्राप्नोति। किं भोः, किम् अन्यत् इति चेत् तदस्ति षड्भ्यो लुक् इति। षट् संज्ञकाः सन्ति ये शब्दाः, ततः परतः जस्यसोः लुक् भवति इत्युच्यते। परतः शतन् इत्यस्मात् परतः जस् अस्ति वा इति चेत् अस्ति। कः सः? शी। जसः स्थाने एव शी खलु आगतः, अतः जस् धर्मः अस्मिन् शी आदेशे अपि स्यादेशे अपि वर्तते वा न वा? तर्हि शी इत्यस्य लुक् भवेत्। केन? षड्भ्यो लुक् इत्यनेन। एवं वा? सत्यम्, एवं। तर्हि किं स्यात्? शतानि इति रूपं न सिद्ध्येत्।
वा न वा? शतन् एतावदेव लप्स्यते। उपधा दीर्घोऽपि न भविष्यति। यथा उपधा दीर्घाय शी इति निमित्तं भवति, तदपि न भविष्यति सर्वनामस्थाने च असम्बुद्धौ इत्यनेन। शतन् इत्येव बहुवचने, द्वितीया बहुवचने अपि शतन् इत्येव लप्स्यते। एवमेव सहस्राणि इत्यत्रापि चिन्तयन्तु। सहस्रम् इत्येव लप्स्यते द्वितीया बहुवचने, सहस्राणि इति न लप्स्यते। तथा वा? आम् तथा, एषा अनिष्टता जायमाना अस्ति। एवं वा? तर्हि कः उपचारः अत्र कर्तव्यः, कः उपायः कर्तव्यः इति चेत् यः उपायः अस्माभिः पठ्यमानः वर्तते सः अत्र आगत्य व्यवस्थां करोति। कः सः उपायः? सः अस्ति परिभाषा। सः उपायः अस्ति एषा परिभाषा। का? सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति। एवं खलु? तर्हि किं तस्याः परिभाषायाः कः अर्थः पठितः? सन्निपातलक्षणः, सन्निपातः नाम तत्र संश्लेषः, संयोगः अथवा सम्बन्धः, लक्षणः, निमित्तम् अस्ति यस्य विधेः। प्रकृते कः विधिः कृतः भवता इति चेत् नुम् विधिः कृतः। एवं खलु? सः नुम् विधिः शत अपि च शि अनयोः कारणात् उत्पन्नः वर्तते। अतः अयं विधिः अनिमित्तं भवति, अर्थात् निमित्तं न भवति। कस्य? तद्विघातस्य, नाम तस्य सन्निपातस्य। शतशि अनयोः कश्चन सम्बन्धविशेषः, सन्निपातविशेषः, संश्लेषविशेषः वर्तते, यस्य कारणात् भवान् नुम् उत्पन्नः अस्ति। अतः भवान् अनयोः एव विनाशस्य कारणं न भवितुमर्हति भोः। अतः प्राप्नुयात् नुम् सहिता शतन् इति संख्या नान्तत्वम्। नान्तत्वाच्च तत्र प्राप्नुयात् षणान्ता षट् इत्यनेन षट्संज्ञा, परन्तु षट्संज्ञायाः प्राप्तौ षड्भ्यो लुक् इत्यनेन शि इत्यस्य लुक् तु कर्तुं नैव शक्यते। यतः अस्मात् सन्निपातात् उत्पन्नः यः नुम् सः अनिमित्तम् अर्थात् कारणं न भवति। यस्य सकाशात् उत्पन्नः, यस्य कारणात् उत्पन्नः तस्य एव विनाशे। अतः षड्भ्यो लुक् इत्यस्य प्रवृत्तिः सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इत्यनया परिभाषया अत्र प्रबाध्यते। तस्य नुमः कृते उच्यते, भोः भवान् षड्भ्यो लुक् इत्यस्य न शृणोतु, भवान् कृतघ्नः अत्र भवितुं नार्हति। अतः भवान् निमित्तभूतः अत्र न भविष्यति शि इत्यस्य लोपाय। अन्यथा शतानि सहस्राणि इत्यादीनि रूपाणि कथं सेत्स्यन्ति? भवान् तु शतानि सहस्राणि इति रूपाणां सिद्ध्यर्थम् उत्पन्नः कृतः अस्ति। भवान् तयोः एव नाशं यदि करिष्यति तर्हि कथं वा इष्टता लप्स्यते? अतः सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इत्यस्याः परिभाषायाः इदम् उदाहरणद्वयम् आदौ सम्यक् अवगन्तव्यम्। समीचीनं। ततः परम् अधुना प्रकृते किमस्ति उच्यमानं तत्र वयम् अग्रे अनुसरामः। समीचीनं। तर्हि इदानीं ग्रन्थः नाम व्याख्याग्रन्थः, मूलग्रन्थोऽपि व्याख्याग्रन्थोऽपि, नाम मूलग्रन्थमादाय व्याख्याग्रन्थः अस्माभिः अग्रे उपसरणीयः। समीचीनं। तत्र पश्यन्तु भवन्तः, उपजीवकम् उपजीव्यस्य विघातकं न भवति इति एतावत्पर्यन्तं व्याख्यायां पठितमासीत् खलु। इदानीं वयम् अग्रिमं विचारम् अवगन्तुं सिद्धाः स्मः।
परिभाषायाः अर्थः पठितः, परिभाषायाः प्रयोजनं किं भवति इति सोदाहरणम् अस्माभिः ज्ञातम्। इदानीम् अग्रे आगच्छन्तु। प्रकृते च, प्रकृते नाम क्व, रामाय इत्यस्मिन् प्रयोगे, रामाय इत्यस्य रूपसिद्धिं वयं जानीमः, अतः तां रूपसिद्धिमपि बुद्धौ स्थापयामः। कथयति, अदन्तसम्बन्धमाश्रित्य प्रवृत्तः यादेशः अदन्तसम्बन्धविघातकस्य दीर्घस्य कथं निमित्तं स्यात् इत्याशङ्क्य परिहरति। अस्तु, परिहारः आशङ्का का, आदौ आशङ्का का, तदनन्तरं तस्याः परिहारः कः इति तु पश्चात् द्रक्ष्यामः। आदौ पङ्क्तेः अस्याः समन्वयनं पश्यामः। कथञ्च सन्निपातपरिभाषा अत्र आगत्य कार्यं करोति इति तद् अवगच्छामः। तस्याः प्राप्तिः कथम् अस्ति तदवगच्छामः। कथयति, प्रकृते च अदन्तसम्बन्धम् आश्रित्य, यादेशः केन कृतः, ङेर्यः इत्यनेन कृतः। कः तस्य अर्थः, अदन्तात् अङ्गात् परस्य ङे इत्यस्य यादेशः स्यात्, एवं खलु। यदि अदन्तम् अङ्गमेव न स्यात्, एवं खलु, तर्हि किं ङे इत्यस्य स्थाने यादेशः भवेत् वा? यादेशाय अदन्तम् अङ्गमपेक्षितं, परतः ङे इति अपि अपेक्षितं। तर्हि किं कथयति, अदन्तसम्बन्धम् आश्रित्य, अदन्तः यः वर्तते राम इति, राम इत्यत्र विद्यमानः यः अकारः अन्ते वर्तते, अथवा इदम् अङ्गमेव राम इति अदन्तं यद् वर्तते, तत्सम्बन्धमाश्रित्य, तत्रापि रामङे अनयोः सन्निपातविशेषः, संश्लेषविशेषः, सम्बन्धविशेषः वर्तते। अनयोः कारणादेव अत्र यादेशः भविष्यति। यादेशे च मुख्यतया तत्र कारणीभूतम् अदन्तम् अङ्गं भवति। अतः अदन्तसम्बन्धम् आश्रित्य प्रवृत्तः यः यादेशः, कथयति, अदन्तसम्बन्धविघातकस्य, एवं खलु। नाम तत्र अदन्तसम्बन्धस्य विघातः कथं भविष्यति, यदा यादेशानन्तरं सुपि च इत्यनेन राम इत्यत्र मकारोत्तरवर्तिनः अकारस्य दीर्घः करिष्यते। वस्तुतः सः दीर्घः अपेक्षितः, परन्तु सन्निपातपरिभाषायाः प्रवृत्त्या कथयति, विघातकस्य दीर्घस्य, विघातः कथं भविष्यति, यदा दीर्घः तस्य स्थाने भविष्यति, रामाय, पूर्वं तु तत्र अकारः अस्ति, तस्य स्थाने दीर्घः भविष्यति, आ इति। दीर्घस्य कथं निमित्तं, नाम कथं कारणं भवितुमर्हति भोः, एवं खलु। सन्निपातलक्षणः विधिः, प्रकृतिसन्निपातलक्षणविधिः यादेशः, सः यादेशः अनिमित्तं भवति, नाम निमित्तं न भवति, कारणं न भवति। कस्य, तस्य विघातस्य, नाम तस्य सन्निपातसम्बन्धविशेषस्य नाशस्य कारणं न भवति। तर्हि अत्र तु अव्यवस्था जायमाना अस्ति सन्निपातपरिभाषाद्वारा, वा न वा? प्रकृते तु सन्निपातपरिभाषाद्वारा अयं यकारः राम इत्यत्र मकारोत्तरवर्तिनः अकारस्य आरूपेण यः विघातः जायमानः अस्ति, तदर्थं कारणीभूतः भवितुं नार्हति खलु। राम इत्यत्र यः अकारः अस्ति, तस्य अकारस्य स्थाने दीर्घस्य आकारस्य प्रवृत्तिः अथवा आदेशः, सः ह्रस्वस्य अकारस्य विघातः एव खलु अस्ति, तस्य विनाशः एव अस्ति खलु। दीर्घ आकारविधानानन्तरम् अथवा दीर्घ आकारादेशविधानानन्तरं क्व सः ह्रस्वः अकारः स्थितः तत्र, यस्य कारणात् अयं यादेशः उत्पन्नः। अतः अयं यादेशः अस्य
अकारस्य विघातस्य वा अर्थात् तस्य विनाशस्य अर्थात् दीर्घ आकाररूपेण तस्य स्थाने आदेशः भवतु इति एतदर्थं कारणीभूतः एषः यादेशः भवितुं नार्हति सन्निपातपरिभाषायाः प्रवृत्त्या। परन्तु एषा तर्हि समस्या खलु जाता। लक्ष्यम् इष्टं किं वर्तते? रामाय। एवं चेत् रामय इत्येव सेत्स्यति। तत्र शतानि सहस्राणि इत्यादीनि तु साधितानि, सत्यम्, अङ्गीकुर्मः। परन्तु प्रकृते रामाय इति तर्हि कथं? रामय इति भविष्यति। रामय इति तु नापेक्षितं, रामाय इत्येव अपेक्षितम्। अतः अस्याः परिभाषायाः अत्र प्रवृत्तिः जायमाना अस्ति। प्रवृत्त्या एतस्य रूपस्य सिद्धिरेव न स्यात् इत्याशङ्क्या परिहरति। नाम सत्यं, सम्यक् शङ्क्यते, परन्तु अस्ति सर्वस्याः अपि समस्यायाः परिहारः। अस्माकं गुरवः वदन्ति स्म, शतकोटिदरिद्राणाम् अनन्तकोटि उपायाः भवन्ति वैयाकरणानां तत्र वैयाकरणानां सविधे। अस्माकं सविधे यावत्यः समस्याः भवन्ति ततोपि कोट्यधिकानि समाधानानि भवन्ति। शतकोटिदरिद्राणाम् अनन्तकोटि उपायाः। शतकोटिदारिद्र्याणि यदि उपस्थितानि तर्हि अनन्तकोटि उपायाः अस्माकं सविधे सन्ति। तर्हि प्रकृते दारिद्र्यं किं जायमानमस्ति? सन्निपातपरिभाषायाः प्रवृत्तिः यत्र नापेक्षिता तत्रापि जायमाना अस्ति। तर्हि कश्चन उपायः तत्र कर्तव्यः। यथा रामाय इत्यादिषु तु सन्निपातपरिभाषा न प्रवर्तेत, शतानि सहस्राणि इत्यादिषु एव प्रयोगेषु सन्निपातपरिभाषा प्रवर्तेत। समीचीनम्। इत्याशङ्के परिहरति। परिहारः कः? पश्यन्तु किं किं कथयति अग्रे पश्यन्तु। सन्निपातलक्षण इत्यादिना मूले पश्यन्तु। सन्निपातलक्षणो विधिरनिमित्तं तद्विघातस्य इति परिभाषा तु नेह प्रवर्तते। नाम एषा परिभाषा तु अत्र न प्रवर्तते। किमर्थं न प्रवर्तते? कथयति। कष्टायक्रमणे इत्यादिनिर्देशेन तस्याः अनित्यत्वज्ञापनात् अत्र सिद्धान्तः, अत्र समाधानम् अस्ति। अस्य एतत् समाधानम् इदानीम् अस्माभिः अवगन्तव्यं वर्तते। तद् अहं वदामि, अस्य सरलतया व्याख्यानं करोमि। उपायः एषः अस्ति। कः? यद्भोः एषा परिभाषा नित्या नास्ति। एषा परिभाषा अनित्या अस्ति। अनित्यत्वं नाम अस्याः कथं सङ्गच्छते इति चेत् क्वचित् प्रवर्तते, क्वचित् न प्रवर्तते। तर्हि प्रश्नः जायेत, क्व प्रवर्तते क्व च न प्रवर्तते इति चेत् तस्य सरलम् उत्तरं किम्? यत्र अस्याः परिभाषायाः प्रवृत्त्या लक्ष्यसिद्धिः जायते तत्र प्रवर्तते। यतः शतानि सहस्राणि इत्यादीनि इत्यादयः प्रयोगाः दृष्टाः। यत्र लक्ष्यसिद्धिर्न जायते, अनिष्टतायाः लाभः भवति, तत्र न प्रवर्तते। यथा रामाय इति समाधानं। परन्तु भोः, वयं भवतः समाधानात् न सन्तुष्टाः। पूर्वपक्षी कथयति। कुतः न सन्तुष्टाः इति चेत् एतादृश अनित्यत्वप्रतिपादने बीजं किं, ज्ञापकं किं, प्रमाणं किं? भवान् यत्र इच्छति तत्र नियमम् उपस्थापयति, यत्र नेच्छति तत्र नियमं नोपस्थापयति। किं भवान् शास्त्रकारः अस्ति वा इति चेत् अस्तु, अहं शास्त्रकारः तु नास्मि, परन्तु युक्तिः अस्ति भोः। तत्र युक्तिं शृणोतु। अस्याः अनित्यत्वज्ञापने शास्त्रमेव प्रमाणं भवति, ऋषिवचनं प्रमाणं भवति।
एवं वा किं तद् ऋषिवचनम् इति चेत् स्वयं यस्य शास्त्रं वयं पठन्तः स्मः स्वयं तत् शास्त्रकृदेव अत्र प्रमाणं वर्तते एवं वा किं कथञ्च इति चेत् पाणिनेः आचार्यस्य एकं सूत्रं भवान् पश्यतु किं सूत्रं कष्टायक्रमणे यथा भवता रामाय इति रूपं साधितं खलु सत्यं तथैव कष्टाय इत्यपि रूपं सिद्ध्यति तत्रापि कष्टशब्दात् ङे प्रत्ययः तस्य यादेशः तदनन्तरं कष्ट इत्यत्र टकारोत्तरवर्ती यः अकारः तस्य अकारस्य दीर्घः दृश्यते यदि सन्निपातलक्षणो विधिनिमित्तं तद्विगः तस्य इति परिभाषा नित्यतया सर्वत्रापि प्रवर्तते स्म तर्हि सुतराम् आचार्यः कष्टाय इति प्रयोगं न करोति स्म कष्टय सन्निपातपरिभाषायाः प्रवृत्त्या तत्रापि विद्यमानं यकारं टकारोत्तरवर्तिनः अकारस्य विघातनिमित्तकत्वेन न स्वीकरोति स्म समीचीनम् अतः स्वयं सूत्रकारः अस्याः परिभाषायाः अनित्यतां ज्ञापयन् अस्ति कष्टाय इत्युक्त्वा एवमेव अन्यानि अपि कदाचित् चतुर्थ्यन्तानि एतादृशानि रूपाणि भवान् अन्वेष्टुम् इच्छति पठतु समग्राम् अष्टाध्यायीं कदाचित् मध्ये अन्यस्मिन् स्थले अपि एवं चतुर्थी लभ्येत एवं खलु परन्तु सद्यः भवतः कृते एकमेव प्रमाणं पर्याप्तम् अस्ति कष्टाय क्रमणे यतः यदि सन्निपातपरिभाषा नित्या स्यात् तर्हि सुतराम् अत्रापि अकारस्य आकारविधानं सिद्धवत्कृत्य अथवा आकारविधानपूर्वकं कष्टाय क्रमणे इत्यस्मिन् सूत्रे कष्टाय इति पदं न पठति स्म सूत्रकारः सूत्रकारश्च अस्माकं कृते प्रामाणिकः कुतः सः ऋषिः अतः प्रकृते वयं वक्तुं शक्नुमः यत् एषा परिभाषा अनित्या वर्तते अस्याः परिभाषायाः नित्यत्वं नास्ति यत्र अपेक्षा तत्रैव वयम् एतां परिभाषां प्रयुञ्जमहे यत्र अनपेक्षा तत्र एतां परिभाषां न प्रयुञ्जमहे लक्ष्यानुरोधेन खलु व्याकरणम् अथवा व्याकरणसम्बद्धाः सर्वेपि नियमाः अतः लक्ष्यं पुरस्कृत्य एव अत्र अस्माभिः सिद्धान्तानाम् उपस्थापनं प्रतिपादनम् अथवा तेषां तत्र प्रयोगः कर्तव्यः समीचीनं तर्हि मन्ये मूले या पङ्क्तिः उक्ता सन्निपातलक्षणो विधिरनिमित्तं तद्विगः तस्य इति परिभाषातुनेः प्रवर्तते कष्टाय क्रमणे इत्यादिनिर्देशेन तस्याः अनित्यत्वज्ञापनात् मन्ये अस्याः पङ्क्तेः समन्वयनं स्पष्टताञ्च भवन्तः श्रोतारस्तत्र प्राप्तवन्तः इति भावयामि ततः अग्रे किं कथयति व्याख्याता इति पश्यामः कथयति तृतीया द्विवचनवत् दीर्घं सिद्धवत्कृत्य आह इति नाम तत्र यथा तृतीया विभक्तेः द्विवचने रामाभ्याम् इति रूपं साधितं तत्रापि सुपि च इत्यनेन खलु दीर्घः अस्माभिः कृतः तद्वत् चतुर्थी विभक्तेः द्विवचने अपि रामाभ्याम् इति रूपम् अवगन्तव्यं भ्यसि परतः भ्यस् प्रत्यये परतः तत्र नास्ति कश्चन विशेषः सम्यक् नैव भ्यस् न भ्यां प्रत्यये परतः अतः एव मूले
तावदेव उक्तवान्। किं रामाभ्यां नाम तत्र यः कोऽपि विशेषः नास्ति, यः विशेषः आसीत् सः तृतीयायां विभक्तौ अस्माभिः पठितः, अतः प्रकृते दीर्घः सम्भवति। अतः प्रकृते यथा पूर्वं रूपं साधितं तद्वद् अधुनापि साधनीयं रामाभ्याम् इति। समीचीनम्। अग्रे इदानीं चतुर्थी विभक्तेः बहुवचनम् अस्ति। रामाय इति साधितं, रामेभ्यः, रामाभ्याम् इति साधितम्। इदानीं रामेभ्यः इति साधनीयं। तत्र कथयति व्याख्याता, भ्यसि नाम राम इति अकारान्तात् शब्दात् पुल्लिङ्गे विद्यमानात् भ्यस् प्रत्ययः विधीयते। राम भ्यस् कथयति, न विभक्तौ इति सस्य नेत्वम्। नाम न विभक्तौ तु स्मः इत्यनेन सूत्रेण भ्यस् इति प्रत्यये यः सकारः तस्य सकारस्य इति संज्ञा न भवति। हलन्त्यम् इत्यनेन प्राप्ता भवति, परन्तु न विभक्तौ तु स्मः इत्यनेन तस्याः निवृत्तिः अपि भवति। अतः सः सकारः तथैव तिष्ठति, दृश्यते, श्रूयते च। सम्यक्। इदानीं रामभ्यस् इत्यवस्थायां कथयति, सुपिच इति दीर्घे प्राप्ते। सुपिच इत्यस्मै सूत्राय यद्यदपेक्षितं तत्तत्सर्वमपि रामभ्यस् इत्यत्र अस्ति। अतः तेन दीर्घः प्राप्यमाणः वर्तते। यदि दीर्घः स्यात् तर्हि रामेभ्यः इति रूपं लप्स्यते वा? न खलु। किं रूपं लप्स्यते? रामाभ्यः इति आकारान्तस्त्रीलिङ्गवत् अत्र पुल्लिङ्गे अपि अनिष्टं रूपं लभ्येत। तन्मा भवेत् इति एतदर्थम् अग्रे सूत्रम् आरभ्यते। सूत्रं च भवति एवं। कथं? बहुवचने झल्येत् इति। सूत्रे त्रीणि पदानि वर्तन्ते। बहुवचनं किं भवति? अस्माभिः पूर्वं पठितम् अस्ति। झलि, बहुवचने इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं पदं भवति। झलि, झलि इति अपि सप्तम्यन्तं भवति। एत्, एत् इति प्रथमान्तं भवति विधीयमानं। तपरकरणं तत्र वर्तते, अतः ए इत्यस्य एव ग्रहणं भवति। समीचीनम्। इति पदच्छेदः। किं किम् अनुवर्तते इति कथयति अग्रे व्याख्याता। अतो दीर्घो यञ् इत्यतः सुपि च इत्यतश्च अत इति सुपि इति चानुवर्तते। अर्थात् अतो दीर्घो यञ् इत्यतः तु अतः इति अनुवर्तते। सम्यक्। सुपि च इत्यस्माच्च सूत्रात् सुपि इति अनुवर्तते। समीचीनम्। कथयति, झलि इत्यनेन सुपि विशेष्यते। नाम प्रकृतसूत्रे यद् झलि इति वर्तते खलु, तेन सह विशेष्य विशेषणसम्बन्धं स्थापयति सुपि इति। कथयति, अतः तदादिविधिः भवति। अतः कथयति, यस्मिन् विधिः इति तदादिविधिः, यस्मिन् विधिस्तदादावल्ग्रहणे। नाम तदन्तविधिः प्राप्यमाणः आसीत्, परन्तु तदन्तविधिं प्रबाध्य प्रकृते सप्तम्याः श्रवणेन तदादिविधिः प्रवर्तते इति। सम्यक्। तदाह झलादाविधि अतोऽङ्गस्येति। मूलसूत्रार्थं पश्यन्तु। झलादौ बहुवचने, नाम तादृशं बहुवचनं, बहुवचने सुपि परे, बहुवचनमपि सुविद्यमानमेव अपेक्षितं। झलादौ बहुवचने सुपि परे अतः अङ्गस्य, तत्र कथयति व्याख्याता, अदन्तस्य अङ्गस्य एकारः स्यात् इति। नाम एकारः भवति इति अर्थः, इति सूत्रस्य अर्थः। अत्र अन्यान् विशेषान् एतत् सूत्रगतान् उदाहरणगतांश्च वयम् अग्रिमे पाठे पठिष्यामः।
सम्यक्। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्यास्य 20 एषः पाठः सम्पन्नतां गतः।